उवाच भगवन् सर्वभूतात्मन् सर्वभूतेषु वै भवान् परमात्मस्वरूपेण स्थितं वेद्मि तदव्ययम् क्षेत्रेषु येषु त्वं चिन्तनीयो मयाच्युत चेतसः प्रणिधानार्थं तन्मामाख्यातुमर्हसि यत्र यत्र च यन्नाम प्रीतये भवतस्तुतौ प्रसादसुमुखो नाथ तन्ममाशेषतो वद। श्रीभगवानुवाच सर्वगः सर्वभूतोऽहं न हि किञ्चिन्मया विना चराचरे जगत्यस्मिन् विद्यते कुरु सत्तमा तथापि येषु स्थानेषु चिन्तनीयोऽहमर्जुन स्तोतव्यो नामभिर्यैस्तु श्रूयतां तद्वदामि ते। पुष्करे पुण्डरीकाक्षं गयायां च गदाधरं लोहदण्डे तथा विष्णुं स्तुवं स्तरति दुष्कृतम् राघवं चित्रकूटे तु प्रभासे दैत्यसूदनं वृन्दावने च गोविन्दं मास्तुवन् पुण्यभाग् भवेत्। जयं जयन्त्या तद्वच्च जयतं हस्तिनापुरे वराहं कर्दमाले तु काश्मीरे चक्रपाणिनम् जनार्दनं च कुब्जाम्रे मधुरायां च केशवं कुब्जके श्रीधरं तद्वद्गङ्गाद्वारो सुरोत्तमम् सालग्रामे महायोगिं हरिं गोवर्धनाचले पिण्डारके च दुर्बाहुं शङ्खोद्धारे च शङ्खिनम् वामनं च कुरुक्षेत्रे यमुनायां त्रिविक्रमम् विश्वेश्वरं तथा शोणे कपिलं पूर्वसागरे श्वेतद्वीपपतिं चापि गङ्गासागरसङ्गमे भूधरं देविकानद्यां प्रयागे चैव माधवम् नरनारायणाख्यां च तथा बदरिकाश्रमे समुद्रे दक्षिणे स्तव्यं पद्मनाभेति फाल्गुना द्वारकायां तथा कृष्णं स्तुवं स्तरति दुर्गतिं रामनाथं महेन्द्राद्रौ ऋषिकेशं तथार्बुदे अश्वतीर्थे हयग्रीवं विश्वरूपं हिमाचले नृसिंहो कृतशौचेतु विपाशायं द्विजप्रियम् नैमिषे यज्ञपुरुषं जम्बूमार्गे तथाच्युतम् अनन्तं सैन्धवारण्ये दण्डके सारङ्गधारिणम् उत्पलावर्तके सौरिं नर्मदायां श्रियपतिं दामोदरं दैवतके नन्दायां जलशायिनम् सर्वयोगेश्वरं चैव सिन्धुसागरसङ्गमे सह्याद्रौ देवदेवेशं वैकुण्ठं माधवे वने सर्वपापहरं विन्ध्ये चोड्रेषु पुरुषोत्तमं हृदये चापि कौन्तेय परमात्मानमात्मनः वटे वटे वैश्रवणं चत्वरे चत्वरे शिवं पर्वते पर्वते रामं सर्वत्र मधुसूदनम् नरं भूमौ तथा नौमि
कौन्तेय गरुडध्वजं वासुदेवं च सर्वत्र संस्मरे ज्योतिषां पतिम् अर्चयन् प्रणमन् स्तुन्वन् संस्मरन् च धनञ्जय एते श्वेतानि नामानि नरपापात् प्रमुच्यते स्थाने श्वेतेषु मन्नाम्ना मेतेषां प्रणयेन्नरः द्विजानां प्रीणनं कृत्वा स्वर्गलोके महीयते नामान्येतानि कौन्तेय स्थानान्येतानि चात्मवान् जपन् वै पञ्चपञ्चाश त्रिसन्ध्यं मत्परायणः त्रीणि जन्मानि यत्पापं चावस्थात्रियते कृतम् त्रीणि जन्मानि यत्पापं चावस्थात्रितये कृतम् तक्षालयत्यसन्दिग्धं जायते च शताङ्कुले द्विकालं वा जपेन्नेव दिवारात्रौ च यत्कृतं तस्माद् विमुच्यते पापात् सद्भावपरमो नरः जप्तान्येतानि कौन्तेय सकृच्चार्धासमन्वितं मोचयन्ति नरं पापाद्य त्रैत्रैव दिने कृतम् मोचयन्ति नरं पापाद्य तत्रैव दिने कृतम् धन्यं यशस्यम् आयुष्यं येयं कुरुकुलोद्वः ग्रहानुकूलतां चैव करोत्यासु न संशयः उपोषितो मत्परमः स्थाने श्वेतेषु मानवः कृतायतनवासश्च प्राप्नोत्यमभिमतं फलम् उत्क्रान्तिरप्यशेषेषु स्थानेष्वेतेषु शस्यसे अन्यस्थानाच्छतगुणे मेतश्वनसिनादिकम् यस्तु मत्परमः कालं करोत्येतेषु मानवः देवानामापि पूज्योऽसौ मम लोके महीयते स्थानेष्वदैतेषु च ये वसन्ति सम्पूजयन्ते मम सर्वकालम् तदेह चान्ते त्रिदवं प्रयान्ति नाकञ्च लोकं समाप्नुवन्ति। अर्जुन उवाच भगवन् सर्वभूतात्मन् सर्वभूतेषु वै भवान् परमात्मस्वरूपेण स्थितं वेद्मि तदव्ययम् क्षेत्रेषु येषु येषु त्वं चिन्तनीयो मयाच्युत चेतसः प्रणिधानार्थं तन्मामाख्यातुमर्हसि यत्र यत्र च यन्नाम प्रीतये भवतस्तुतौ प्रसादसुमुखो नाथ तन्ममाशेषतो वद। श्रीभगवानुवाच सर्वगः सर्वभूतोऽहं न हि किञ्चिन्मया विना चराचरे जगत्यस्मिन् विद्यते कुरु सत्तमा तथापि येषु स्थानेषु चिन्तनीयोऽहमर्जुन स्तोतव्यो नामभिर्यैस्तु श्रूयतां तद्वदामि ते। पुष्करे पुण्डरीकाक्षं गयायां च गदाधरं लोहदण्डे तथा विष्णुं स्तुवं स्तरति दुष्कृतं राघवं चित्रकूटे तु प्रभासे दैत्यसूदनं वृन्दावने च गोविन्दं मास्तुवन् पुण्यभाग् भवेत्। जयं जयन्त्या तद्वच्च जयतं हस्तिनापुरे वराहं कर्दमाले तु
काश्मीरे चक्रपाणिनम् जनार्दनं च कुब्जाम्रे मधुरायां च केशवं कुब्जके श्रीधरं तद्वद्गङ्गाद्वारो सुरोत्तमम् सालग्रामे महायोगिं हरिं गोवर्धनाचले पिण्डारके चतुर्बाहुं शङ्खोद्धारे च शङ्खिनम् वामनं च कुरुक्षेत्रे यमुनायां त्रिविक्रमम् विश्वेश्वरं तथा शोणे कपिलं पूर्वसागरे श्वेतद्वीपपतिं चापि गङ्गासागरसङ्गमे भूधरं देविकानद्यां प्रयागे चैव माधवम् नरनारायणाख्यां च तथा बदरिकाश्रमे समुद्रे दक्षिणे स्तव्यम् पद्मनाभेति फाल्गुना द्वारकायां तथा कृष्णं स्तुवं स्तरति दुर्गतिं रामनाथं महेन्द्राद्रौ ऋषिकेशं तथार्बुदे अश्वतीर्थे हयग्रीवं विश्वरूपं हिमाचले नृसिंहो कृतशौचेतु विपाशायं द्विजप्रियम् नैमिषे यज्ञपुरुषं जम्बूमार्गे तथाच्युतम् अनन्तं सैन्धवारण्ये दण्डके सारङ्गधारिणम् उत्पलावर्तके सौरिं नर्मदायां श्रियपतिं दामोदरं दैवतके नन्दायां जलशायिनम् सर्वयोगेश्वरं चैव सिन्धुसागरसङ्गमे सह्याद्रौ देवदेवेशं वैकुण्ठं माधवे वने सर्वपापहरं विन्ध्ये चोड्रेषु पुरुषोत्तमम् हृदये चापि कौन्तेय परमात्मानमात्मनः वटे वटे वैश्रवणं चत्वरे चत्वरे शिवं पर्वते पर्वते रामं सर्वत्र मधुसूदनम् नरं भूमौ तथा नौमि कौन्तेय गरुडध्वजं वासुदेवं च सर्वत्र संस्मरे ज्योतिषां पतिम् अर्चयन् प्रणमन् स्तुन्वन् संस्मरं च धनञ्जय एते श्वेतानि नामानि नरपापात् प्रमुच्यते स्थाने श्वेतेषु मन्नाम्ना मेतेषां प्रणये नरः द्विजानां प्रीणनं कृत्वा स्वर्गलोके महीयते नामान्येतानि कौन्तेय स्थानान्येतानि चात्मवान् जपन् वै पञ्चपञ्चाश त्रिसन्ध्यं मत्परायणः त्रीणि जन्मानि यत्पापं चावस्थात्रियते कृतं त्रीणि जन्मानि यत्पापं चावस्थात्रितये कृतं तक्षालयत्यसन्दिग्धं जायते च शताङ्कुले द्विकालं वा जपेन्नेव दिवारात्रौ च यत्कृतं तस्माद् विमुच्यते पापात् सद्भावपरमो नरः जप्तान्येतानि कौन्तेय सकृच्चार्धासमन्वितं मोचयन्ति नरं पापाद्य त्रैत्रैव दिने कृतं मोचयन्ति नरं पापाद्य तत्रैव दिने कृतं धन्यं यशस्यम् आयुष्यं येयं कुरुकुलोद्वः
ग्रहानुकूलतां चैव करोत्यासु न संशयः। उपोषितो मत्परमः स्थानेष्वेतेषु मानवः कृतायतनवासश्च प्राप्नोत्यमभिमतं फलम्। उत्क्रान्तिरप्यशेषेषु स्थानेष्वेतेषु सस्यसे अन्यस्थानाच्छतगुणे मेतश्वनसिनादिकम्। यस्तु मत्परमः कालं करोत्येतेषु मानवः देवानामापि पूज्योऽसौ मम लोके महीयते। स्थानेष्वदैतेषु च ये वसन्ति सम्पूजयन्ते मम सर्वकालम् तदेह चान्ते त्रिदवं प्रयान्ति नाकञ्च लोकं समाप्नुवन्ति। अर्जुन उवाच भगवन् सर्वभूतात्मन् सर्वभूतेषु वै भवान् परमात्मस्वरूपेण स्थितं वेद्मि तदव्ययम्। क्षेत्रेषु येषु येषु त्वं चिन्तनीयो मयाच्युत चेतसः प्रणिधानार्थं तन्मामाख्यातुमर्हसि। यत्र यत्र च यन्नाम प्रीतये भवतस्तुतौ प्रसादसुमुखो नाथ तन्ममाशेषतो वद। श्रीभगवानुवाच सर्वगः सर्वभूतोऽहं न हि किञ्चिन्मया विना चराचरे जगत्यस्मिन् विद्यते कुरु सत्तमा। तथापि येषु स्थानेषु चिन्तनीयोऽहमर्जुन स्तोतव्यो नामभिर्यैस्तु श्रूयतां तद्वदामि ते। पुष्करे पुण्डरीकाक्षं गयायां च गदाधरं लोहदण्डे तथा विष्णुं स्तुवं स्तरति दुष्कृतम्। राघवं चित्रकूटे तु प्रभासे दैत्यसूदनं वृन्दावने च गोविन्दं मास्तुवन् पुण्यभाग् भवेत्। जयं जयन्त्या तद्वच्च जयतं हस्तिनापुरे वराहं कर्दमाले तु काश्मीरे चक्रपाणिनम्। जनार्दनं च कुब्जाम्रे मधुरायां च केशवं कुब्जके श्रीधरं तद्वद्गङ्गाद्वारो सुरोत्तमम्। सालग्रामे महायोगिं हरिं गोवर्धनाचले पिण्डारके चतुर्बाहुं शङ्खोद्धारे च शङ्खिनम्। वामनं च कुरुक्षेत्रे यमुनायां त्रिविक्रमं विश्वेश्वरं तथा शोणे कपिलं पूर्वसागरे। श्वेतद्वीपपतिं चापि गङ्गासागरसङ्गमे भूधरं देविकानद्यां प्रयागे चैव माधवम्। नरनारायणाख्यां च तथा बदरिकाश्रमे समुद्रे दक्षिणे स्तव्यं पद्मनाभेति फाल्गुना। द्वारकायां तथा कृष्णं स्तुवं स्तरति दुर्गतिं रामनाथं महेन्द्राद्रौ ऋषिकेशं तथार्बुदे। अश्वतीर्थे हयग्रीवं विश्वरूपं हिमाचले नृसिंहो कृतशौचेतु विपाशायं द्विजप्रियम्। नैमिषे यज्ञपुरुषं जम्बूमार्गे तथाच्युतं
अनन्तं सैन्धवारण्ये दण्डकेशारङ्गधारिणम् उत्पलावर्तके सौरिं नर्मदायां श्रियपतिं दामोदरं दैवतके नन्दायां जलशायिनम् सर्वयोगेश्वरं चैव सिन्धुसागरसङ्गमे सह्याद्रौ देवदेवेशं वैकुण्ठं माधवे वने सर्वपापहरं विन्ध्ये चोड्रेषु पुरुषोत्तमम् हृदये चापि कौन्तेय परमात्मानमात्मनः वटे वटे वैश्रवणं चत्वरे चत्वरे शिवं पर्वते पर्वते रामं सर्वत्र मधुसूदनम् नरं भूमौ तथाप्नोमि कौन्तेय गरुडध्वजं वासुदेवं च सर्वत्र संस्मरे ज्योतिषां पतिम् अर्चयन् प्रणमन् स्तुन्वन् संस्मरं च धनञ्जय एते श्वेतानि नामानि नरपापात् प्रमुच्यते स्थाने श्वेतेषु मन्नाम्ना मेतेषां प्रणये नरः द्विजानां प्रीणनं कृत्वा स्वर्गलोके महीयते नामान्येतानि कौन्तेय स्थानान्येतानि चात्मवान् जपन् वै पञ्चपञ्चाश त्रिसन्ध्यं मत्परायणः त्रीणि जन्मानि यत्पापं चावस्थात्रियते कृतं त्रीणि जन्मानि यत्पापं चावस्थात्रितये कृतं तक्षालयत्यसन्दिग्धं जायते च शताङ्कुले द्विकालं वा जपेन्नेव दिवारात्रौ च यत्कृतं तस्माद् विमुच्यते पापात् सद्भावपरमो नरः जप्तान्येतानि कौन्तेय सकृच्चार्धासमन्वितं मोचयन्ति नरं पापाद्य त्रैत्रैव दिने कृतं मोचयन्ति नरं पापाद्य तत्रैव दिने कृतं धन्यं यशस्यम् आयुष्यं येयं कुरुकुलोद्वः ग्रहानुकूलतां चैव करोत्यासु न संशयः उपोषितो मत्परमः स्थाने श्वेतेषु मानवः कृतायतनवासश्च प्राप्नोत्यमभिमतं फलम् उत्क्रान्तिरप्यशेषेषु स्थाने श्वेतेषु सस्यसे अन्यस्थानाच्छतगुणे मेतश्वनसिनादिकम् यस्तु मत्परमः कालं करोत्येतेषु मानवः देवानामापि पूज्योऽसौ मम लोके महीयते स्थानेष्वदैतेषु च ये वसन्ति सम्पूजयन्ते मम सर्वकालम् तदेह चान्ते त्रिदवं प्रयान्ति नाकञ्च लोकं समाप्नुवन्ति इति श्रीविष्णुधर्मोत्तरे तृतीयखण्डे मार्कण्डेयवज्रसंवादे अर्जुनं प्रति कृष्णोपदेशे स्थानविशेषकीर्तनमाहात्म्यवर्णनो नाम पञ्चविंशत्युत्तरशततमोऽध्यायः सम्पूर्णम्।